त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतादहं गन्धध्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियं कुङ्कुमं शोभनं दिव्यं सर्वधा मङ्गलप्रदं मया नीतं मया देवी तुभ्यं दास्यामि शाम्भविः। श्रीगुरुभ्यो नमः। हरिः ओं। पूर्वोक्ते वङ्गनविशेषणविशिष्टायानां शुभते श्रीमान् श्रीमतः गोत्रोद्भवस्य पराशरसुगोत्रोद्भवस्य शेषगिरिरावनामदेस्य वाणीश्रीनाम्नीं सगुडुम्भानां ततः कर्णिनेशगोत्रोद्भवस्य वेङ्कटेश्वरनामदेस्य चूडामणिनाम्नीं सन्दीपनामदेस्य पद्मिनीनाम्नीं साई षण्मुखीनामदेस्य सगुडुम्भानां हरितसगोत्रोद्भवस्य सन्तोषकुमारनामदेस्य अश्विनीनाम्नीं चेतनानाम्नीं लक्ष्मी केयूरानामदेस्य सगुडुम्भानां ततः संदर्भం ఉందండి सगुडुम्भानां सबान्धवानां सकलक्षेमां स्थैर्य धैर्य वीर्य विजया भयारोग्यैश्वर्य परमेश्वर परमेश्वरी महापुण्यलिंगेश्वर स्वामिन अनुग्रह सिद्ध्यर्थं विद्या उद्योग व्यापार व्यवसाय सकल सर्वरंगेन अत्यंतानुकूल्यता फल सिद्ध्यर्थं दिन प्रवर्धमान सिद्ध्यर्थं पुण्यलिंगेश्वर स्वामिनदा शक्तिः अर्चन पूजामहं करिष्ये। महापुण्यलिंगेश्वराय नमः, शिवाय नमः, महेश्वराय नमः, शंभवे नमः, पिनाकिने नमः, श्रीकराय नमः, वामदेवाय नमः, विरूपाक्षाय नमः, कपर्दिन्ये नमः, नीललोहिताय नमः, शिंकराय नमः, शूलपाणे नमः, कट्वांगिने नमः, विष्णुवल्लभाय नमः, शिविष्टाय नमः, अंबिकानाथाय नमः, श्रीकंठाय नमः, पुण्यलिंगेश्वर स्वामिये नमो नमः। नानाविध परिमलपत्र पुष्पपूजामहं समर्पयामि। मंगलनीराजनं कृत्वा श्री पुण्यलिंगेश्वर स्वामिये नमो नमः। అమ్మా నాన్న అనాథాశ్రమంలో జీవిస్తున్న 600 మంది అనాథులకు జరుగుతున్న నిత్యాన్నదానానికి మానవత్వంతో సాయమందించిన మీకు కృతజ్ఞతలు తెలుపుతూ మీరు మీ కుటుంబం ఎల్లవేళలా బాగుండాలని శ్రీ పుణ్యలింగేశ్వర స్వామిని సేవాశ్రమం వేడుకుంటుంది.